शिवाय नमः। नमः भगवते भद्राय सुखकलपठितं शृण्वन्ते श्यामलाङ्गे यस्ते कण्ठे सरोजे सस्यकलाधरा वल्लभे नारायणे कल्लाबद्धानियमि समिलताञ्चोला रत्नवस्त्रा मातङ्गे शङ्खपत्र मधुर मधुमदा शिभाला। ॐ ऋषिर्वाच। चण्डिकाय जपस्ते ततो दैत्या चन्द्रमुण्डो पुरोगमः चतुरङ्गबलोपेतायुधगुब्धायुधा। स्वाहा चण्डिकाय। तत्र सिद्धे ततो देवीं सहस्रं व्यवस्थितां सिंहसुपरिशैलेन्द्र सुदेमहृतां जने। स्वाहा चण्डिकाय। दुष्टं समागातमुद्यमां चक्रुरुद्यता आकृष्टता पशिचित्तास्तसान्ये तुच्छमयि। स्वाहा चण्डिकाय। गोपेन।